वेल्कं टु दैवास् श्री श्रीदोट्टाचार्या अरुलिय श्रीनृसिंहमङ्गलं घटिकाचलशृङ्गाग्र विमानोदरवासिने निखिलामरसेव्याय नरसिंहाय मङ्गलम् उदीचिरङ्गनिवसत् सोमनस्तोमसूक्तिभिः नित्याभिवृद्धयशसे नरसिंहाय मङ्गलं सुदावल्लीपरिष्वङ्गरभीकृतवक्षसे घटिकात्रिनिवासाय श्रीनृसिंहाय मङ्गलं सर्वारिष्टविनाशाय सर्वेष्टफलदायिने घटिकाद्रिनिवासाय श्रीनृसिंहाय मङ्गलं मध्यनित्यनिवासिने भक्तोचिताय भवतात् मङ्गलं समाहा श्रीमत्यै विष्णुचित्तार्य मनोनन्दनहेतवे नन्दनन्दनसुन्दर्यै गोदायै नित्य त्यमङ्गलं श्रीमन्महाभूतपुरे श्रीमत्केशवयज्वनः कान्तिमत्यां प्रसूताय यतिराजाय मङ्गलं पादुके यतिराजस्य कथयन्ति यदाख्यया तस्य दाशरते पादौ शिरसादारयाम्यहम् श्रीमते रम्यजामातृ मुनीन्द्राय महात्मने श्रीरङ्गवासिने भूयात् नित्यश्रीनित्यमङ्गलं सौम्यजामातृयोगीन्द्र चरनाम्बुजषट्पदं देवराजगुरुं वन्दे दिव्यज्ञानप्रदं शुभम् तनयं विनयाधिकं प्रज्ञानिधिं प्रपद्येहं श्रीनिवासमहागुरुं चण्डमारुतवेदान्तविजयादि स्वसूक्तिभिः वेदान्तरक्षकायास्तु महाचार्याय मङ्गलम् इति श्रीनृसिंहमङ्गलम्